श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं नवतितमः सर्गः सहता अश्वोमा तेजा भूमौ तिष्ठन् निशाचरः इन्द्रजित् परमक्रुद्ध सम्प्रजज्वाल तेजसा तौ धन्विनौ जिगां सन्ता वन्यो आजिगान् सन्ता वन्योऽन्यभि अमिषु बिभृशं विजयेनाभिनिष्क्रान्तौ वने राजवृषा निबर्हयन् कश्चान्योन्यं ते राक्षसवनौकसः भर्तारं न जुहुर्युद्धे सम्पतन्तस्ततस्ततः ततस्तान् राक्षसान् सर्वान् हर्षयन् रावणात्मजः स्तुन्वानो हर्षमाणश्च इदं वचनमब्रवीत् तमसा बहुले नेमाः संसक्ता सर्वतो दिशः नेह विज्ञायते स्वो वा परो वा राक्षसोत्तमाः दृष्टं भवन्तो युध्यन्तु हरीणां मोहनाय वै अहं तु रथमास्थाय आगमिष्यामि संयुगे तथा भवन्तः कुर्वन्तु यते मे हि वनौकसः न युध्येयुं महात्मानः प्रविष्टे नगरं मयि इत्युक्त्वा रावणसुते रावणसुतो वञ्चयित्वा वनौकसः प्रविवेश पुरीं लङ्कां रथहेतोरमित्रः सरतं भूषयित्वाथ रुचिरं हेम भूषितं प्रासासि शरसंयुक्तं युक्तं परमवाजिभिः अधिष्ठितं हयज्ञेन सूतेनाप्तोपदेशिनः आरुरोह महातेज रावणि समितिञ्जयः स राक्षसगणैर्मुक्तैर्वृतो मन्दोदरिसुतः निर्ययौ नगराद् वीरः कृतान्तबलचोदितः सोऽपि निष्क्रम्य नगराद् इन्द्रजित् परमौजसा अभ्ययाञ्च वनैर् श्वलैर् लक्ष्मणं सहस विभीषणं ततो रथस्तमालोक्य सौमित्री रावणात्मजं वानराश्च महावीर्या राक्षसश्च विभीषणः विस्मयं परमं जग्मुर्लाघवात् तस्य धीमतः रावणश्चापि संक्रुद्धो रणे वानरयूतपान् पातयामास बाणै बाणौघैः शतशोतसहस्रशः समण्डलीकृतधनु रावणि समितिञ्जयः हरिणभ्यहनुत्क्रुद्धः परं लाघवमास्थितः ते वद्यमाना हरयो नाराचैर्भीमविक्रमैः सौमित्रीं शरणं प्राप्ताः प्रजापतिमिव प्रजाः ततः समरकोपेन ज्वलिता रघुनन्दनः चिच्छेदकार्मुकं तस्य दर्शयन् पाणिलाघवम् सोऽन्यत्कार्मुकमादाय सज्जं चक्रे त्वरन्निव तदप्यस्य त्रिभिर्बाणैर्लक्ष्मणो निरकृन्तत अथैनं छिन्नदन्वानम् आशिविषविशोपमैः विव्याघोरसि सौमित्री रावणीं पञ्चभिशरैः ते तस्य कायं निर्भिद्य महाकार्मुकनिस्पृताः निपेतुर्धरणीं बाणा रक्ता इव महोरगाः सच्छिन्नधन्वारुधिरं वमन्वक्त्रेण रावणिः जग्राहकार्मुकश्रेष्ठं दृढज्यं बलवत्तरं सलक्ष्मणं समुद्दिश्य परं लाघवमास्थितः ववश शरवर्षाणि पुरन्दरः मुक्तमिन्द्रजिता तत्तु शरवर्षमरिन्दमः आवारयद सम्भ्रान्तो लक्ष्मणसुदुरासदम्
सन्दर्शयामास तदा रावणिं रघुनन्दनः असम्भ्रान्तो महातेजस्तदद्भुतमिवाभवत् ततस्तान् राक्षसान् सर्वान् स्त्रिभिरेको एकैकमाहवे अविद्यत् परमक्रुद्धः शीघ्रास्त्रं सम्प्रदर्शयन् राक्षसेन्द्रस्तु तं चापि अबाणौघैः सह समताडयत् सोऽतिविद्धो बलवतात् शत्रुणा शत्रुधातिना असक्तं प्रेषयामास लक्ष्मणाय बहून् शरान् तान् प्राप्तान् शतैर्बाणैश्चित्तेत परवीरः सारथेरस्य चरणे रतिनो रथसत्तमः शिरोजहारधर्मात्मा बल्लेनानतपर्वणा असूतास्तेहयास्तत्र रथमुहुरविक्लवाः मण्डलान् यति धावन्ति तदद्भुतमिवाभवत् अमर्षवशमापन्नः सौमित्रिर्दृढविक्रमः प्रत्याविद्यद्धयास्तस्य शरैर्वित्रासयन् रणे अमर्षमाणस्तत्कर्म रावणस्य सुतोरणे विव्याददशभिर्बाणैः सौमित्रिं रोमहर्षणं ते तस्य वज्रप्रतिमाः शरा सर्वविशोपमाः विलयं जग्मुरागत्य कवचं काञ्चनप्रभम् अभेद्य कवचं मत्वा लक्ष्मणं रावणात्मजः ललाटे लक्ष्मणं बाणै सुपुङ्गै स्त्रिभिरिन्द्रजित् अविद्यत् परमक्रुद्धः शीघ्रमस्त्रं प्रदर्शयन् तैपृषत्कैललाटैस्तैः शुशुभे रघुनन्दनः रणाग्रे समरश्लाघी त्रिशृङ्ग इव पर्वतः अर्दिता बाणौ राक्षसेन तदा मृगे तमाशु प्रतिविव्याध लक्ष्मणः पञ्चभिः शरैः विकृष्येन्द्रजितो युद्धे वदने शुभकुण्डले लक्ष्मणेन्द्रजितौ वीरौ महाबलशरासनौ अन्योन्यं जग्नुर्ति तु वीरौ विशिकैर् भीमविक्रमौ ततः शोणितदिग्धाङ्गौ लक्ष्मणेन्द्रजितावुभौ रणे तौ तेजतुर्वीरौ पुष्पिताविव किङ्क्षुकौ तौ परस्परमभ्येत्य सर्वगात्रेषु धन्विनौ घोरैर्विव्यधतुर्बाणैः कृतभावावुभौ जये ततः समरकोपेन संयुतो रावणात्मजः विभीषणं त्रिभिर्बाणैः विव्याधवदने शुभे अयोमुखैस्त्रिभिर्विद्वा राक्षसेन्द्रं विभीषणम् एकैकानभिविव्याध तान् सर्वान् हरियूतपान् तस्मै दृढतरं क्रुद्धो जगान गदया हयान् विभीषणो महातेजा रावणे सदुरात्मनः सहताश्वादय वादवप्लुत्य रथान्मतितसारथिः अथ शक्तिं महातेजा पितृव्याय मुमोचः तामा पतन्तीं सम्प्रेक्ष्य सुमित्रानन्दवर्धनः चिच्छेदनिशितैर्बाणै दशगापात युद्ध यद्भुवि तस्मै दृढधनुः क्रुद्धो हताश्वाय विभीषणः वज्रस्पर्श समान् पश्य ससर्जोरसि मार्गणान् ते तस्यं कायं भिष्ट्वा
विष्ट्वातु रुक्मपुङ्कानिमित्तगाः बभूवुर्लोहिता दिग्धा रक्ता इव महोरगाः सपितृव्यस्य संक्रुद्ध इन्द्रजिच्छरमादते उत्तमं रक्षसां मध्ये यमदत्तं महाबलम् तं समीक्ष्य महातेज महेशुं तेन संदितं लक्ष्मणोऽभ्यादते बाणम् अन्यद्भीमपराक्रमः कुबेरेण स्वयं स्वप्ने यद्यत्तमितात्मना दुर्जयं दुर्विषह्यं च सेन्द्रैरपि सुरासुरैः तयोस्तु धनुषी श्रेष्ठे बाहुभिपरिगोपमैः विकृष्यमाने बलवत् कौञ्चाविव चुकुजतुः ताभ्यां तु धनुषी श्रेष्ठे संहितौ सायकोत्तमौ विकृष्यमाणो वीराभ्यां वृषं जज्वलतु श्रिया तौ भासयन्तावाकाशं धनुर्भ्यां विशिखौ च्युतौ मुखेन मुखमाहत्य सन्निपेततु रोजसां सन्निपातस्तयोशासि चरयोर् घोररूपयोः सधूमविस्फुलिङ्गश्च तज्जोग्निर्दारुणोऽभवत् तौ महाग्रहसङ्काशावन्योन्यं सन्निपत्य च सङ्ग्रामे शतधा यातौ मेदिन्यां चैव पेततुः शरौ प्रतिहतौ दृष्ट्वा तावुभौ रणमूर्धनि व्रीडितौ जातरोषौ च रोषौ च लक्ष्मणेन्द्रजितौ तदा स संरब्धस्तु सौमित्रीरस्त्रं वारुणा वारुणमादते रौद्रं महेन्द्रजि जिद्युद्धे अप्यसृजद्युद्ध विष्टितः तेन तद्विहतं शस्त्रं वारुणं परमाद्भुतं ततः क्रुद्धो महातेज इन्द्रजित् समितिञ्जय आग्नेयं सन्धते दीप्तं सलोकं संक्षिपन्निव सौयेनास्त्रेण तं वीरो लक्ष्मणः पर्यवारयत् अस्त्रं निवारितं दृष्ट्वा रावणिक्रोधमूर्छितः आदते निशितं बाणम् आसुरं शत्रुदारणम् तस्माच्चापद्विनिष्येपेतुर्बास्वराद्गूढमुद्गराः शूलानि च सुषुष्ण भुषुण्ड्यश्च गदा खड्गा परश्वगाः तद्दृष्ट्वा लक्ष्मणः सङ्ख्ये घोरमस्त्रं सुदारुणम् अवार्यं सर्वभूतानां सर्वशास्त्रविदारणम् माहेश्वरेण द्युतिमांस्तदस्त्रं प्रत्यवारयत् तयो समभवद्युद्धम् अद्भुतं रोमहर्षणं गगनस्थानि भूतानि लक्ष्मणं पर्यवारयन् भैरवाभिहृते भीमे युद्धे वानररक्षसान् भूतैर्महभिराकाशं विस्मितैरावृतं बभौ ऋषयः पितरो देवा गन्धर्वगरुडोरणाः शतक्रतुं पुरस्कृत्य ररक्षुर्लक्ष्मणं रणे अथान्यं मार्गणः श्रेष्ठं सन्दधे राघवानुजः कुताशनसमस्पर्शं रावणात्मजधारणम् सुपत्रमनुवृत्ताङ्गं सुपर्वाणं सुसंस्थितं सुवर्णविकृतं वीरः शरीरान्तकरं शरं दुरावारं दुर्विषमं राक्षसानां भयावहम् आशीविषविषप्रख्यं देवसङ्गैः समर्चितं येन शक्रो महातेज दानवान् अजयत् प्रभुः
पुरा देवासुरे युद्धे वीर्यवान् हरिवानः वाहनः अतैन्द्रमस्त्रं सौमित्रिः संयुगेष्वपराजितं शरश्रेष्ठं धनुश्रेष्ठे विकर्षन्निदमब्रवीत् सदाय मित्रदलनं विचकर्ष शरासनम् सज्जमायम्य दुर्दर्शः कालो लोकक्षये यथा सङ्गायं धनुषि श्रेष्ठे विकर्षन्निदमब्रवीत् लक्ष्मीवान् लक्ष्मणो वाक्यम् अर्थसाधकमात्मनः धर्मात्मा सत्यसन्धश्च रामो दाशरथिर् यदि पौरुषे च प्रतिद्वन्द्वस्तथै तदैनं जहि रावणिम् इत्युक्त्वा बाणमाकर्ण निकृष्य तपजिह्यगम् लक्ष्मणसमरे वीरः ससर्जेन्द्रजितं प्रति ऐन्द्रास्त्रेण समायुज्य लक्ष्मणः परवीरः तच्छिरशशिरस्त्राणं श्रीमज्ज्वलितकुण्डलं प्रमत्तेन्द्रजितः कायात् पातयामास भूतले तद्राक्षसतनूजस्य भिन्नस्कन्धं शिरो महत् तपनीयनिभं भूमौ तदृशे रुधिरोक्षितम् हतः स निपपाथात धरण्यां रावणात्मजः कवची सशिरस्त्राणे विप्रविद्धशरासनः चुक्कुषुस्ते ततः सर्वे वानरासविभीषणः हृष्यन्ते निहते तस्मिन् देवा वृत्रवधेयुता वधेयता अतान्तरिक्षे भूतानां ऋषीणां च महात्मनां जज्ञेये जतसन्नादो गन्धर्वात् सरमापि सरसामपि जज्ञेत जयसन्नादो गन्धर्वाप्सरसामपि पतितं समाभिज्ञाय राक्षसी स महाचमो वद्यमानादिशो बेजे हरिभिर्जितकाशिभिः वानरैर्वद्यमानास्ते शस्त्राद्युत्सृज्य राक्षसाः लङ्गामभिमुखा सश्रुर्भ्रष्टसंज्ञा प्रधाविताः दुद्रुवुर्बहुधा भीता राक्षसा शतशो दिशाः त्यक्त्वा प्रहरणान् सर्वे पट्टिशासि परश्वधान् केच्छिल्लङ्कां परित्रस्ताः प्रविष्टा वानरार्दिताः समुद्रे पतिता केचित् केचित् पर्वतमाश्रिताः हतमिन्द्रजितं दृष्ट्वा शयानं चरणा प्रणक्षितौ राक्षसानां सहस्रेषु न कश्चित् प्रत्यदृश्यत यतास्तं गत आदित्ये नावतिष्ठन्ति रश्मयः तथा तस्मिन्निपतिते राक्षसास्ते गता दिशः शान्तरश्मिरिवादित्यो निर्वाणैव पावकः बभूवस महाबाहुर्व्यपास् गत जीवितः व्यपास्तगत जीवितः प्रशान्त पीडा बहुलो विनष्टारिः प्रहर्षवान् बभूव लोकः पतितो राक्षसेन्द्रसुते यतदा हर्षं च शक्रो भगवान् सह सर्वैर्मह महर्षिभिः जगाम निहते तस्मिन् राक्षसे पापकर्मणि आकाशे चापि देवानां शुश्रुवे दुन्दुभिस्वनः नृत्यद्भिरः सरोभिश्च गन्धर्वैश्च महात्मभिः ववर्षुः पुष्पवर्षाणि तदद्भुतमिवाद्भवत् प्रशशामहते तस्मिन् राक्षसे क्रूरकर्मणि
शुद्धापो नभश्चैव जगृषुर्देवदानवाः आजग्मुः पतिते तस्मिन् सर्वलोकभयावहे ऊचुश्च सहितास्तुष्टा देवगन्धर्वदानवाः निज्वरा शान्तकलुषा ब्राह्मणा विचरन्त्विति ततोऽभ्य अभ्यनन्दन् संहृष्टाः समरे हरियूतपाः तमप्रतिबलं दृष्ट्वा हतं नैरुतपं पुङ्गवं विभीषणो हनुमांश जाम्बवाञ्च चक्षयूतपः विजयेनाभिनन्दन्तस्तुष्टुवुश्चापि लक्ष्मणम् इवे क्षेडन्तश्च प्लवन्तश्च गर्जन्तश्च प्लवङ्गमाः लब्धलक्षारघुसुतं परिवार्योपतस्थिरे लाङ्गूलानि प्रविद्यन्तः स्फोटयन्तश्च वानराः लक्ष्मणो जयतीत्येव वाक्यं विश्रावयंस्तदा अन्योन्यं च समाश्लिष्य हरयो हृष्टमानसाः चक्रुरुच्चावन चावचगुणा राघवाश्रय सत्कथाः तदसुकुरमताभिवीक्ष्य हृष्टा प्रियसुहृदो युधि लक्ष्मणस्य कर्म परममुपलबन्ध बन्मनप्रहर्षं विनिहतमिन्द्ररिपुं निशम्य देवाः इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे नवतितमः सर्गः।